विन्ध्याचलतः रात्रौ वयं काशीं प्राप्तवन्तः। तत्र लक्ष्मणभवन इति स्थाने रात्रौ विश्रामं कृत्वा अग्रिमे दिने प्रातःकाले 7 एव अस्माकम् अयोध्यायाः प्रवासः गीतरामायणस्य मधुरस्वरैः आरब्धः। अयोध्यानगर्याः महाद्वारतः एव नगर्याः भव्यतां वयं द्रष्टुं शक्नुमः। तत्र प्राप्य प्रथमं शरयूतीर्थस्य स्नानार्थं वयं गताः। तदा गीतरामायणस्य शरयूतीरावरी अयोध्या इति गीतस्य पुनः पुनः स्मरणम् अभवत्। तत्रादौ हनुमानगढीं प्राप्ताः, किन्तु तत्र महान् जनसम्मर्दः आसीत्। अतः बहिस्थः एव हनुमतः आज्ञां गृहीत्वा अयोध्यायाः लोकप्रिया खुर्चन् लस्सी इति शीतपेयं पीत्वा अग्रे दर्शनपङ्क्तौ प्राप्ताः। 2 घण्टानन्तरम् अत्यन्तं रमणीयं भगवतः रामस्य दर्शनं भूत्वा वयं सर्वे आनन्दिताः अभवन्। जय श्रीराम इति जयकारेण अस्माकं दिनमपि समाप्तम्।